तर्हि कर्मधारय समास स्वीकारे कुत्र दोषः अधातुः इति किम् अपि काकस्येनायते। भट्टजी भवतां कृते पुनः एकवारं कथयामि। यदि कर्मधारय समासः स्वीक्रियते चेत् एतत् संज्ञापदेन यथा धातु संज्ञायाः ग्रहणं तद्वत् प्रातिपदिक संज्ञायाः अपि ग्रहणं कर्तुं शक्यते। अतः एतत् संज्ञा इत्युक्ते प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्ति तदितर टिप् विभक्ति तत्समभिव्यहारापेक्षयैव लोके अर्थ विषयक बोधजनकत्वं वर्तते। सेनाय शब्दस्य अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति। अतः अर्थवत्वाभावादेव सेनाय इत्यस्य प्रातिपदिकत्वं न प्राप्तम्। अतस्तद्वारणाय अधातु इति पर्युदासः न करणीयः। किन्तु भगवता भाष्यकृता अधातु इति पर्युदासस्य प्रयोजनं दत्तम् अपि काकस्येनायते इति वाक्य घटक सेनाय इत्यस्य प्रातिपदिक संज्ञा मा भूत् तद्भाष्यम् असंगतं स्यात्। तस्य भाष्यस्य संगतये अत्र एतत् संज्ञापदे षष्ठी तत्पुरुष समासः स्वीकार्यः। एवंच वृत्तित्वं षष्ठ्यर्थः एतत् वृत्ति विशिष्टा संज्ञा, इसमें रहने वाली जो संज्ञा एतत् संज्ञा अर्थात यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत् एतत् पदेन गृह्यते। सेनाय घटक सेनायते घटक सेनाय इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता तत् एतत् पदेन गृह्यते। तद् वृत्ति संज्ञा प्रातिपदिक संज्ञा न वर्तते अपितु धातु संज्ञा तत्फलभूता विभक्तिः दिवादि विभक्तिः तदितर घटपटादि स्वादि विभक्तिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्ति। अतः अर्थवत्वेन प्रातिपदिकत्वं प्राप्तं तद्व्यावृत्त्यर्थम् अधातु पर्युदासः सार्थकः भवति। अतः षष्ठी तत्पुरुष समासः स्वीकार्यः न कर्मधारयः। एवं खलु। किन्तु इदानीं षष्ठी तत्पुरुष समास स्वीकारेपि कृत्तद्धित समासाश्चैति सूत्रस्थ भाष्य विरोधापत्ति। तत्र भाष्यं कथं वर्तते। कृत्तद्धित समासाश्च मनोरमायाम् अर्थवदित्य निवृत्ति सामर्थ्यात् तदन्ति विधिः इत्युक्तं खलु। तर्हि कृदन्तस्य तद्धितान्तस्य अर्थवतः प्रातिपदिक संज्ञा भवति। एतादृश सूत्रार्थ स्वीकारे यथा गार्ग्य गर्गस्य गोत्रापत्यं गार्ग्य इत्यस्य तद्धितान्तत्वेन प्रातिपदिक संज्ञा भवति। तदवत् देवदत्तो गार्ग्य विसर्गरहितस्य देवदत्तो गार्ग्य इत्यस्यापि प्रातिपदिक संज्ञा प्राप्ता। कुतः अर्थवत्वेन। कथम अर्थवत्वम् अस्ति। गार्ग्य इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता। तर्हि एतत् इत्युक्ते गार्ग्य तद्वृत्ति विशिष्टा या संज्ञा प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्ति तदितर घटपटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं वर्तते कस्य गार्ग्य इत्यस्य। अतः तस्य प्रातिपदिकत्वं प्राप्तं। तद्वदेव देवदत्तो गार्ग्य इत्यस्यापि प्रातिपदिकत्वं प्राप्तम्। इदानीं देवदत्तो गार्ग्य इत्यस्य कृदंत निबंधना प्रातिपदिक संज्ञा न अपेक्षते। गार्ग्य इत्यस्यैव क्षम्यतां देवदत्तो गार्ग्य इत्यस्य तद्धितान्त निबंधना प्रातिपदिक संज्ञा न अपेक्षते अपितु गार्ग्य इत्यस्यैव तद्धितान्त निबंधना प्रातिपदिक संज्ञा अपेक्षते। तदर्थं भगवता भाष्यकृता प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः कृत्तद्धित समासाश्चैति सूत्रे प्रवृत्तिः कारिता। यदि प्रवृत्ति क्रियते चेत् तदाद्यंशस्य उपस्थितिः एवंच कृत् तदादि तद्धित तदादि येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधि एवंच कृदंत तदादि यह अर्थवान तद्धितान्त तदादि यह अर्थवान तस्य प्रातिपदिक संज्ञा भवति इति सूत्रार्थः। इदानीं गार्ग्य इदमेव तद्धितान्त तदादि वर्तते न तु देवदत्तो गार्ग्य। देवदत्तो गार्ग्य इति तद्धितान्त तदादि अस्ति नास्ति।
तद्धितान्त तदादि कः वर्तते? गार्ग्य इत्येव तद्धितान्त तदादि अस्ति। देवदत्तो गार्ग्य इति तद्धितान्त तदादि न वर्तते। कथं ज्ञायते न वा? न ज्ञायते चेत् मया शीघ्रं वक्तव्यम्। तद्धितान्त तदादि इत्यस्य अर्थः भवति तद्धितान्त तदादि इत्यत्र कर्मधारय समासः। तद्धितान्तश्चासौ तदादिश्च इति तद्धितान्त तदादि। तद्धित प्रत्ययः अन्त्ये यस्य असौ तद्धितान्तः, तस्य प्रकृतिः आदौ यस्य असौ तदादिः। तत् इत्युक्ते प्रकृतिः। यस्मात् प्रत्ययो विहितः तस्य प्रत्ययस्य प्रकृतिः। तर्हि प्रकृतिः आदौ यस्य यस्य सः तदादिः। प्रत्ययान्तश्च तदादिश्च इति प्रत्ययान्त तदादि। अर्थात् यस्मिन् समुदाये प्रत्ययः भवेत् अन्ते तस्य प्रकृति भवेत् आदौ। सः समुदायः प्रत्ययान्त तदादि समुदायः कथ्यते। तद्धितान्त तदादि इत्यर्थः इत्युक्ते तद्धित प्रत्ययः अन्ते तस्य प्रकृतिः आदौ यस्य समुदायस्य सः समुदायः तद्धितान्त तदादि। गार्ग्य इत्यत्र पश्यन्तु, गर्ग शब्दात् यय प्रत्ययः विहितः। तर्हि गार्ग इत्यत्र गर्ग यय प्रत्ययः अन्ते वर्तते न वा? अस्ति खलु? तस्य प्रकृतिः गर्ग नस्। षष्ठ्यन्तात् यय प्रत्ययः अस्ति खलु? तस्यापत्यं। षष्ठ्यन्तात् समर्थ सुबन्तात् अपत्यम् इत्यर्थे यय प्रत्ययः। तर्हि गर्ग नस् इति प्रकृतिः वर्तते यय प्रत्ययस्य। सः आदौ अस्ति न वा? अतः गर्ग नस् यय इति तद्धितान्त तदादि वर्तते। देवदत्तो गार्ग्य इति तद्धितान्त तदादि नास्ति। गार्ग्य इति तद्धितान्त तदादि तु वर्तते, किन्तु देवदत्तो गार्ग्य इति तद्धितान्त तदादि नास्ति। यतोहि अस्मिन् समुदाये आदौ कः अस्ति? देवदत्तः। स यय प्रत्ययस्य प्रकृतिः न वर्तते। तस्मात् तद्धितान्त तदादिः देवदत्तो गार्ग्य इति नास्ति। अतः तद्धितान्त तदादि निबन्धना देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञा न भवति। एवं खलु? तर्हि प्रत्यय ग्रहण परिभाषायाः प्रयोजनं किं दत्तं भाष्यकृता? गार्ग्य इत्यस्य प्रातिपदिक तद्धितान्त निबन्धना प्रातिपदिक संज्ञा मा भूत्। एतदर्थं कृत्तद्धित समासाश्चैति सूत्रे प्रत्यय ग्रहणे यस्मात् सविहितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिः स्वीकरणीया। एवं खलु? इदानीम् एता परिभाषायाः प्रयोजन प्रतिपादक परक भाष्यस्य असंगतिः। परिभाषायाः प्रयोजनं किं दत्तं? यदि परिभाषायाः प्रवृत्ति न स्यात् तर्हि कुत्र दोषः स्यात्? इत्यत्र प्रातिपदिक संज्ञा स्यात्। सत्यां हि प्रातिपदिक संज्ञायां देवदत्त पदोत्तर सुविभक्तेः लुक् स्यात् सुपो धातु प्रातिपदिकयोः इति सूत्रेण। तर्हि परिभाषायाः प्रयोजनं दत्तं देवदत्तो गार्ग्य इत्यत्र। इदानीं परिभाषायाः प्रवृत्तिं विना देवदत्तो गार्ग्य इत्यत्र प्रातिपदिकत्वं वक्तव्यं। परिभाषा प्रवृत्तेः अनन्तरं प्रातिपदिकत्वं नास्ति इति वक्तव्यं। तदा एव प्रयोजनं सिद्धं भवितुमर्हति खलु? इदानीं परिभाषायाः प्रवृत्तिः यस् प्रत्यय ग्रहण परिभाषायाः प्रवृत्तिः अत्र कृत्तद्धित इति सूत्रे न क्रियते। तावतापि देवदत्तो गार्ग्य इत्यस्य प्रातिपदिकत्वं न प्राप्नोति अर्थवत्वाभावात्। कथम्? इदानीम् एतत् संज्ञा फलभूत एतस्य इत्युक्ते एतत् वृत्ति विशिष्टा या संज्ञा। तर्हि देवदत्तो गार्ग्य इति समुदाय निष्ठ या संज्ञा प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्ति तदितर देवदत्त पदोत्तर सुविभक्तिः तत्समभिव्यहारापेक्ष्यैव लोके अर्थ विषयक बोधजनकत्वं वर्तते देवदत्तो गार्ग्य इत्यस्य। अनपेक्षया उत्पत्स्यमान स्वादि विभक्तितर देवदत्त पदोत्तर सुविभक्ति अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते। अतः
अर्थवत्वाभावादेव तस्य प्रातिपदिकत्वं न प्राप्तं भगवता भाष्यकृता प्रत्यय ग्रहण परिभाषायाः यत् प्रयोजनं दत्तं तत् प्रयोजनम् असंगतं स्यात् अतः षष्ठी तत्पुरुष समासः अपि स्वीकर्तुं न शक्यते। एवं खलु इदानीम् उच्यते सिद्धान्ते षष्ठी तत्पुरुष समास एव तथापि अत्र परिभाषायाः प्रवृत्ति अभावे अर्थवत्वम् अस्ति परिभाषायाः प्रवृत्ति अभाव परिभाषायाः प्रवृत्त्यनन्तरम् अर्थवत्वं न वर्तते इति वक्तव्यम्। लक्षणेन कृत्तद्धित समासाश्च इति सूत्रे प्रत्यय ग्रहण परिभाषायाः प्रवृत्ति अभावे देवदत्तो गार्ग्य इत्यत्र प्रातिपदिकत्वं प्राप्तं परिभाषायाः प्रवृत्त्यनन्तरं प्रातिपदिकत्वं न प्राप्तम्। एवं खलु तर्हि इदानीं षष्ठी तत्पुरुष समासे तथा उच्यते चेत् परिभाषायाः सूत्रे प्रवृत्ति प्रयोजन प्रतिपादक भाष्यस्य संगतिः स्यात् खलु तर्हि उच्यते न अवगम्यते। इदानीं परिभाषायाः प्रवृत्त्यभावे देवदत्तो गार्ग्य इत्यस्य प्रातिपदिकत्वं प्राप्तं कुतः परिभाषायाः प्रवृत्त्यभावे। इदानीं सूत्रार्थः कीदृशः भवति स्म तद्धितान्तः यः अर्थवान् तत् प्रातिपदिक संज्ञकं भवति। इदानीम् अर्थवत्वं तद्धितान्ते न विशेष्यम् अपितु विशेषणं भवति। अर्थवान् तद्धितान्त अत्र येन विधिस्तदन्तस्य इति सूत्रेण तदन्त विधि एवञ्च अर्थवदन्तं यत् तद्धितान्तम् अर्थवदन्तं यत् तद्धितान्तं तत् प्रातिपदिक संज्ञकं स्यात् इति सूत्रस्य अर्थः प्रत्यय ग्रहण परिभाषायाः प्रवृत्ति अभाव पक्षे कः सूत्रार्थः तत् प्रातिपदिक संज्ञकं स्यात्। इदानीम् अर्थवत्वं गार्ग्य शब्दे वर्तते न वा तर्हि अर्थवान् अन्ते यस्य असौ अर्थवद अन्त एवञ्च तद्धितः अन्ते यस्य असौ तद्धितान्तः तर्हि देवदत्तो गार्ग्य इति समुदायस्य अन्ते अर्थवान् गार्ग्य शब्दः अस्ति न वा येन विधिस्तदन्तस्य तद्धितान्ते अर्थवदिति अभेद संबंधेन विशेषणम् अतः येन विधिस्तदन्तस्य इति सूत्रेण परिभाषायाः प्रवृत्ति संज्ञा विधौ प्रत्यय ग्रहणे तदन्त ग्रहणं नास्ति यत्र साक्षात् संज्ञा अनिष्ठ विधेयता निरूपित उद्देश्यता वच्छेदकम् उद्देश्यता प्रयोजकं पदं भवति तत्रैव परिभाषायाः प्रवृत्तिः न भवति खलु परिभाषाया तदन्त विधेय निषेधः अत्र तु प्रातिपदिक संज्ञा अनिष्ठ विधेयता निरूपित साक्षात् उद्देश्यता प्रयोजकं प्रत्ययबोधकं पदं नास्ति परिभाषा न प्रवर्तते चेत् तदन्त विधि भवति। हाँ शब्द स्वरूपं विशेष्यमादाय तर्हि कुत्र तद्धितान्ते तद्धितान्ते अर्थवद इति विशेषणम् हाँ वद कः नियमः कस्य नियमस्य विरोधः इदानीम् अनर्थक तद्धित प्रत्ययः भवति खलु अनर्थक तद्धितस्य व्यावृत्त्या इदानीम् अर्थवत्व विशेषणं तद्धितान्ते आवश्यकं वर्तते बहवः तद्धितान्त शब्दाः अनर्थकाः सन्ति खलु इदानीं तेषाम् अनर्थकानां व्यावृत्त्यर्थम् इदानीम् अर्थवत् विशेषणम् आवश्यकं वर्तते चेत् कुतः नियमस्य विरोधः हाँ किन्तु कः उक्तवान् किन्तु एवं
तर्हि सर्वे प्रत्ययाः अर्थवन्तः इत्युक्ते क्वचित् स्वार्थबोधकत्वेन अर्थवत्वं, क्वचिच्च प्रकृत्यर्थबोधकत्वेन अर्थवत्वं। क्वचित् स्वार्थबोधकत्वेन अर्थवत्वं, क्वचित् स्वप्रकृत्यर्थबोधकत्वेन अर्थवत्वम्। अतएव प्रत्ययः इति सूत्रे स्व स्वप्रकृत्यर्थ अन्यतरा प्रत्ययाधिकार पठितत्वे सति स्वप्रकृत्यर्थान्यतरार्थबोधकत्वं प्रत्ययत्वम् इति लक्षणं कृतमस्ति खलु। प्रत्ययाधिकार पठितत्वे सति स्वार्थस्य बोधकः यः स प्रत्ययः, स्वप्रकृत्यर्थस्य बोधकः यः स प्रत्ययः, तेन स्वार्थिकानामपि प्रत्ययसंज्ञा भवति। अतः प्रत्यय इति महासंज्ञा करणेन स्वार्थिकः तद्धित् प्रत्ययः नास्ति इति वक्तुं न शक्यते खलु। शक्यते। अतः अर्थवत्व विशेषणस्य व्यावृत्त्यं वर्तते। तर्हि अर्थवदन्तं यत् तद्धितान्तं तत् प्रातिपदिकसंज्ञकं स्यात्। अत्र गार्ग्य इत्यत्र समन्वयः व्यपिदेशिवद्भावेन अर्थवान् वर्तते गार्ग्य इति न वा। एवञ्च अर्थवदन्तं तद्धितान्तं व्यपिदेशिवद्भावेन गार्ग्य इति तस्य प्रातिपदिकसंज्ञा भविष्यति। अत्र देवदत्तो गार्ग्य इत्यत्र अर्थवान् कः अस्ति। तर्हि अर्थवदन्तम् अयं समुदाय अर्थवदन्तः अयं समुदायः अस्ति न वा। एवञ्च तद्धितान्तः तद्धितसंज्ञकः प्रत्ययः यय प्रत्ययः सः प्रत्ययः अस्य समुदायस्य अन्ते अस्ति न वा। अस्ति। अतः अर्थवदन्त तद्धितान्त समुदायः भवति गार्ग्य इति तस्य प्रातिपदिक संज्ञा प्राप्ता। तद्वारणाय इदानीं प्रत्ययग्रहण परिभाषायाः प्रवृत्ति कर्तव्या। यदा क्रियते तदा अर्थवदन्तं यत् तद्धितान्त तदादिः अर्थवदन्तम् अपि अस्ति तद्धितान्तम् अपि अस्ति, किन्तु अयं समुदायस्तु तद्धितान्त तदादि न वर्तते इति कृत्वा अस्य व्यावृत्तिः भवति। अतः एतत् संज्ञा इत्यत्र षष्ठी तत्पुरुष समास एव सिद्धान्ते स्वीकरणीयः। पढ़ जाइए। एतत् संज्ञा इत्यत्र च एतस्य संज्ञा इति षष्ठी तत्पुरुषः एतद्वृत्तित्व विशिष्ट संज्ञा फलभेद फलभतेत्यर्थः फलभूतेत्यर्थः तेन अधातुरिति किम् अपि काकः शेनायते इति भाष्यं स्वरसतः उपपद्यते। कर्मधारयेतो एतत् संज्ञापदेन प्रातिपदिक संज्ञायाः एव ग्रहणे प्रातिपदिक संज्ञाफलभूत स्वादि विभक्तितर ते समभिव्याहारापेक्षया न भवति बोधः। पृच्छामि प्रेमकान्तिजी बोधः हाँ पठन्तु। इदानीम् एते भट्टमहोदयाः पठन्तः सन्ति। यस्य यस्य बोधः न भवति सः वदेत् मम न भवति। हाँ स्वादि विभक्तितर ते समभिव्याहारापेक्षया एव अर्थबोधकजनकत्वेन निरुक्तार्थवत्वविरहादेव प्रातिपदिक संज्ञा अप्रवृत्त्या अधातुग्रहण फल अधातुग्रहण फल उपपादन परक उपपादनम् अनुपपन्नं स्यात्। न च षष्ठी तत्पुरुषेऽपि देवदत्तो गार्ग्य इत्यत्र प्रत्ययग्रहण परिभाषया तदाद्युपस्थित्या देवदत्तो गार्ग्य इत्यस्य तद्धितान्त तदादित्व अभावात् न प्रातिपदिकत्वमिति भाष्योक्तं तत्परिभाष अप्रवृत्तिफलकथनम् अनुपपन्नमेव। देवदत्तो गार्ग्य इत्यस्य एतद्वृत्ति विशिष्ट प्रातिपदिक संज्ञा फलभूत उत्पत्स्यमान स्वादि विभक्तितर गार्ग्यपदोत्तरस्तु गार्ग्यपदोत्तर समभिव्याहारापेक्षया एव अर्थबोधजनकतया अर्थवत्व अभावेनैव तत्र प्रातिपदिकत्व आपत्ति निरास संभवादिति वाच्यम्। गार्ग्यपदोत्तर इति न देवदत्त पदोत्तर इति योजनीयम्। एतत् संज्ञा फलभूत विभक्तितर
देवदत्तो गार्ग्यः इति नास्ति, देवदत्तो गार्ग्य एवं खलु। अन्यथा देवदत्तो गार्ग्य इत्यस्य प्रातिपदिक संज्ञा तत्फलभूता विभक्तिः उत्पत्स्यमान स्वादि विभक्ति तद इतर देवदत्त पदोत्तर सुविभक्ति तत्समभिव्यहारापेक्षयैव लोके अर्थ विषयक बोधजनकत्वं वर्तते देवदत्तो गार्ग्य इत्यस्य। अत्र यदि दोषः दातव्यश्चेत् देवदत्तो गार्ग्यः इत्येतत् घटक देवदत्तो गार्ग्य इत्यत्र आपत्तिः। यत् देवदत्तो गार्ग्यः घटक देवदत्त गार्ग्य इत्यत्र परिभाषायाः प्रवृत्त्यभावे आपत्तिः, तदा गर्गपदोत्तर सुविभक्ति इति धर्तुं शक्यते एवं खलु। उभयतापि दोषः न अवगतवती। कुत्र? हाँ, देवदत्तो गार्ग्य इत्यत्र यदि गार्ग्य इति निर्विभक्तिकं पदं गृह्यते चेत् तस्य स्वातन्त्र्येण प्रयोगार्हत्वं वर्तते। एतेषां नव्यानान्नये यत्र स्वातन्त्र्येण प्रयोगार्ह पूर्वावयवकः स्वातन्त्र्येण प्रयोगार्ह अर्थवत् उत्तरावयवकः यः संघातः तस्य चेत् तर्हि समासस्यैव तेन वाक्यस्य न। अत्र स्वातन्त्र्येण प्रयोगार्ह अर्थवत् उत्तरावयवकत्वम् अत्र अस्ति नास्ति? तस्य स्वातन्त्र्य निर्विभक्तिकस्य गार्ग्य इत्यस्य प्रयोगार्हत्वं वर्तते नास्ति। अतः समास ग्रहणकृत नियमेनापि व्यावृत्तिः कर्तुं न शक्यते। देवदत्तो गार्ग्य इत्यत्र सुरहित गार्ग्य इत्यस्य निरुक्तार्थवत्वेन अर्थवदन्तं यत् तद्धितान्तम् इत्यर्थककृत्तद्धितेति सूत्रेण गार्ग्यवद्देवदत्तो गार्ग्य इत्यस्यापि तदापत्तेः इत्याशयेन भाषि संगतेः। इदानीं यथा गार्ग्य इत्यस्य प्रातिपदिकत्वं वर्तते अर्थवदन्तं तद्धितान्तत्वं वर्तते गार्ग्य इत्यत्र, तद्वत् अर्थवदन्तं तद्धितान्तत्वं देवदत्तो गार्ग्य इत्यत्रापि अस्ति। अतः तस्यापि प्रातिपदिकत्वं प्राप्तं। तद्वारणार्थं कृत्तद्धित समासाश्चैति सूत्रे प्रत्यय ग्रहणे यस्मात् सवितस्तदादेस्तदन्तस्य ग्रहणम् अस्याः परिभाषायाः प्रवृत्तिः स्वीकरणीया। यदा प्रवृत्तिः स्वीक्रियते चेत् सूत्रार्थः भवति अर्थवदन्तं यत् तद्धितान्त तदादि। तर्हि अर्थवदन्तत्वमपि अस्ति तद्धितान्तत्वमपि अस्ति देवदत्तो गार्ग्य इत्यत्र, किन्तु तद्धितान्त तदादित्वं न वर्तते। तस्मात् इदानीं परिभाषायाः यत् फलं भगवता भाष्यकृता प्रतिपादितं तत् फलं संगच्छते। लोके इति उपादानात् हरिषु इत्यत्र शास्त्रे सोः प्रकृत्यनपेक्षया अर्थबोधजनकत्वेपि न अर्थवत्वम्। इदानीं लोक लक्षणे लोके इति पदस्य किमर्थम् उपादानं? तर्हि शास्त्रे अधिकरणार्थे सप्तमी विभक्ति प्रयुज्यते खलु, किन्तु लोके तु सप्तम्याः प्रयोगमात्रेण अधिकरणत्वस्य न प्रतीतिः भवति। अतः इदा हरिषु इत्यत्र सोः अर्थवत्वं न भवति। लोके सोः तथा विरहादिति तत्त्वम्। तथा अधिकरण रूपार्थवाचकत्वाभावात् इति तत्त्वम्। इदानीं पुनः केचित्तु अग्रे अत्र लक्षणे विभक्ति पदं स्पष्टार्थकं नावश्यकं, केवलम् एतत् संज्ञा फलभूतेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् इदमेव लक्षणमस्तु। तावता खट्वा इंद्राणि वरुणानि इत्यादि सर्वत्र स्थले एतत् संज्ञा फलभूत विभक्ति प्रत्यय आनुक इतर घटपटादि समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं वर्तते। खट्व गौर इंद्र इत्यादिषु सर्वेषु अतः तस्य प्रातिपदिक संज्ञा भविष्यति। तस्मात् विभक्ति पदं स्पष्टार्थं वर्तते, विभक्ति पदं आवश्यकं नास्ति। अन्ये तु विभक्ति पदं व्यर्थमेव
एतत् संज्ञाफलभूत इतर इत्येतावदैव सामञ्जस्य इत्याहुः। इत्याहुः। एधाञ्चक्रे हाँ, शृण्वन्तु। इदानीं विभक्तिपदं हाँ? का? विलम्बः भवति किम्? ठीक ठीक बोलो भैया। हाँ, थक गए।